ॐ श्री कृष्णाय परमात्मने नमः। ॐ श्री कृष्णाय परमात्मने नमः। अथ अथ द्वादशोऽध्यायः। द्वादशोऽध्यायः। भक्तियोगः। भक्तियोगः। अर्जुन उवाच। अर्जुन उवाच। अर्जुन उवाच। एवं सततयुक्ता ये। एवं सततयुक्ता ये। एवं सततयुक्ता ये। भक्तास्त्वां पर्युपासते। भक्तास्त्वां पर्युपासते। भक्तास्त्वां पर्युपासते। ये चाप्यक्षरमव्यक्तम्। ये चाप्यक्षरमव्यक्तम्। ये चाप्यक्षरमव्यक्तम्। तेषां के योगवित्तमाः। तेषां के योगवित्तमाः। तेषां के योगवित्तमाः।